आकाशवाण्याः दिल्लीस्थं केन्द्रम् संस्कृतसौरभस्यान्तर्गतं संस्कृतवार्ताः श्रूयन्ताम्। विषयः वर्तते कालिदासस्य साहित्यपरिचयः। वार्ताकर्त्री अस्ति डॉक्टर शिक्षा सेमवालः। कालिदासः भारतस्य महनीय कविकारत्वेन सुप्रथित नाटककारत्वेन आविश्वं सुप्रसिद्धः वर्तते। यद्यपि ऐतिहासिकदृष्ट्या कालिदासस्य जन्मस्थानस्य कर्मस्थानस्य च विषये विदुषां मध्ये मतवैविध्यं दरीदृश्यते, तथापि कालिदासस्य काव्यगतोत्कर्षता निखिल विश्वे समादरणीया। राजशेखरेण कालिदास इति नाम्नः सुप्रथितानां कवित्रयाणां समुल्लेखः कृतः। संस्कृतसाहित्ये कालिदास नाम्ना 40 रचनानां वर्णनं समुपलभ्यते, परम् एतासु रचनासु केवलं 7 प्रामाणिकाः सन्ति। कालिदासस्य रचनासु सर्वादौ कुमारसम्भवस्य विषये परिचर्चां कुर्मः। मान्यता अस्ति यत् कुमारसम्भवमेव कालिदासस्य प्रारम्भिकी कृतिः अस्ति, यस्मिन् कालिदासेन गौरीशङ्करस्य विवाहः, कुमारकार्तिकेयस्य जन्म एवं कार्तिकेयद्वारा तारकसंहारस्य कथा निरूपिता अस्ति। यद्यपि महाकाव्येऽस्मिन् 17 सर्गाः सन्ति, तथापि प्रारम्भिक 8 सर्गाः एव कालिदासविलिखिता इति मन्यन्ते। अस्य महाकाव्यस्य सर्वोत्कृष्टः सर्गः पञ्चमो सर्गः वर्तते, यत्र शिवप्राप्त्यर्थं शिवप्रमोदनाय च पार्वत्याः अतिघोरतपस्य वर्णनमस्ति। अस्मिन्नेव सर्गे ब्रह्मचारी वेषधारी शिवः पार्वत्याः प्रेम परीक्षणाय आगच्छति, कथयति च अद्य प्रभृत्य वनताङ्गी तवास्मि दासः क्रीतस्तपोभिरिति वादिनि चन्द्रमौलौ। सप्तमे सर्गे गौरीशङ्करस्य पाणिग्रहणस्य वर्णनमस्ति, यत्र विवाहपूर्वं पार्वत्या शृङ्गारः, विवाह हेतोः शिवागमनोत्सुक नारीणां रमणीयाः चेष्टाः वर्णिताः सन्ति। सर्गस्यास्य 7 श्लोकाः रघुवंशे अपि यथावत रूपेण उपनिबद्धाः सन्ति। रघुवंशमहाकाव्यं कालिदास विरचितं द्वितीयं महाकाव्यमस्ति। 29 सर्गेषु निबद्धे अस्मिन् महाकाव्ये 69,500 श्लोकाः सन्ति। ग्रन्थेऽस्मिन् दिलीपादि 30 सूर्यवंशीराज्ञां वर्णनमस्ति। अन्तिमराजा अग्निवर्णस्य वर्णनेन साकम् अस्य वंशस्य पतनोऽपि कालिदासेन प्रदर्शितम्। अस्मिन् महाकाव्ये कालिदासेन भारतस्य एकस्य प्रख्यात राजवंशस्य उत्थानं पतनं च वर्णयन् स्वराजनैतिक दर्शनस्य अभिज्ञानमपि कारितं, यत् प्रजासेविनां राज्ञाम् उत्थानं भवति। यो राजा प्रजायाः उपेक्षां करोति तस्य विध्वंसं सुनिश्चितम् अस्ति। सूर्यवंशीराज्ञां वर्णने कालिदासेन वाल्मीकि रामायणस्य वंशावल्याः अनुकरणं नैव कृतम्, अपितु वायुपुराणस्य विष्णुपुराणस्य च वंशावल्याः अनुकरणं कृतमस्ति। कालिदास विरचितः तृतीयो ग्रन्थः मेघदूतमस्ति। ग्रन्थोऽयम् एकं खण्डकाव्यमस्ति। आधुनिक समीक्षकानुसारेण ग्रन्थोऽयं गीतिकाव्यस्य प्रथमा महत्त्वपूर्णा रचना वर्तते। कुमारसम्भवं, रघुवंशं, मेघदूतं च संयुक्तरूपेण लघुत्रयी अपि कथ्यते। मन्दाक्रान्ता छन्दे निबद्धा 15 श्लोकयुता एषा रचना 2 भागयोः विभक्ता अस्ति। 63 श्लोकयुतः प्रथमो भागः पूर्वमेघ इति नाम्ना ज्ञायते, द्वितीयो भागः उत्तरमेघ वर्तते, यस्मिन् 52 श्लोकाः सन्ति। मेघदूतस्य कथा काल्पनिका वर्तते, यत्र कविना कल्पितं यत् अलकापुरी निवासी एको यक्षः स्वप्रियतमायाः परमोनुरागी आसीत्। कुबेरस्य शापेन सः 1 वर्षपर्यन्तं रामगिरिवने प्रेषितमासीत्। प्रावृट्कालारम्भे मेघं दृष्ट्वा सः स्वप्रियतमायै सन्देशप्रेषणाय उत्कण्ठितो अभूत्। काव्यस्य पूर्वभागे मेघस्य यथोचितं स्वागतं कृत्वा रामगिरितः उत्तरमेघे अलकापुरीनगरस्य वैभवस्य वर्णनं कुर्वन् यक्षेण स्वगृहस्य अभिज्ञानमपि निरूपितमस्ति। अचेतनमेघे चेतनसन्देशवाहकस्य कल्पनया कालिदासेन न केवलं स्वकाव्यकौशलस्य परिचयः प्रदत्तः, अपितु मनोभावानां मनोहराभिव्यक्तिना तेन काव्योऽयं सरसरुचिपूर्णं विनिर्मितम्। ऋतुसंहारः कालिदासप्रणीतं द्वितीयं गीतिकाव्यं वर्तते, यस्मिन् ग्रीष्म ऋतुतः वसन्त ऋतुपर्यन्तं 6 ऋतूनां शृङ्गारमय वर्णनं प्रस्तुतमस्ति।
ग्रन्थेऽस्मिन् 44,000 श्लोकाः सन्ति। केचित् विद्वांसः ग्रन्थस्यास्य प्रामाणिकतां सन्देहास्पदं मन्यन्ते, परं बहुसंख्यकविद्वांसः ग्रन्थोऽयं कालिदासविरचितमेव मन्यन्ते। ग्रन्थस्यास्य आरम्भः प्रचण्डग्रीष्मवर्णनेन, अन्तः च वसन्तस्य मादकसौन्दर्यचित्रणेन भवति। काव्यस्यास्य भाषा सरला, स्वाभाविका, प्रवाहपूर्णा च वर्तते। कालिदासेन अनुप्रासयुतस्य पदविन्यासस्य बहुधा प्रयोगो विहितः। पद्येषु मुक्तककाव्यस्य प्रभावः दरीदृश्यते, यद्यपि ते नायकनायिकायाः संवादरूपेण परस्परनिबद्धाः सन्ति। कालिदासेन मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं नाम्ना त्रयाणां नाटकानामपि रचना कृता। कालिदासविरचितानि एतानि नाटकानि एतावतानि सुप्रसिद्धानि सन्ति यत् विश्वस्मिन्नपि विश्वे कालिदासेन नाटककारत्वेन ख्यातिः समर्जिता। मालविकाग्निमित्रम् एकम् ऐतिहासिकं नाटकम् अस्ति, यस्मिन् शुङ्गवंशीयराज्ञः अग्निमित्रस्य विदर्भदेशस्य राजकुमारी मालविकया सह विवाहस्य कथा वर्णिता अस्ति। रूपकेऽस्मिन् अग्निमित्रस्य पिता पुष्यमित्रस्य अश्वमेधयज्ञस्य निर्विघ्नपरिसमाप्तिः, वसुमित्रस्य यवनविजयः अपि निरूपितास्ति। इमे वृत्तान्ते भारतीयेतिहासे सुख्याते वर्तेते। राजप्रासादे भवितानां प्रेमप्रसङ्गानां, विलासानां, विदूषकादीनां च वर्णनद्वारा कालिदासेन कथानकम् इतोपि आनन्ददायकं विनिर्मितम्। कालिदासविरचितं द्वितीयं नाटकं विक्रमोर्वशीयम् एकं त्रोटकमस्ति। विक्रमोर्वशीये पुरुरवाराज्ञः उर्वश्यः च प्रेमकथा वर्णितास्ति। कथानकोऽयं ऋग्वेदात्, शतपथब्राह्मणाच्च समुद्धृतः अस्ति। मत्स्यपुराणे समुपवर्णितायाः उर्वश्यः कथायाः कथावस्तुनः सर्वाधिकसाम्यमस्ति। कालिदासेन स्वकाव्यप्रतिभया पुरातनाख्यानं नूतनत्वेन प्रस्तुतम्। यथा भरतस्य शापः, उपवने उर्वश्यः लतारूपेण परिवर्तनम्, इन्द्रस्य वरं चेति। विक्रमोर्वशीये पात्राणां चित्रणे, भाषाभिव्यक्त्यां कवेः विकासोन्मुखी प्रतिभा उद्भासिता भवति। कालिदासेन ग्रन्थेऽस्मिन् सम्भोग-विप्रलम्भ-शृङ्गारद्वयोः मार्मिकोद्भावनं कृतमस्ति। कालिदासस्य सर्वाधिकसुप्रसिद्धः विश्वविख्यातरचना अभिज्ञानशाकुन्तलमस्ति। कालिदासस्य नाट्यकौशलस्य प्रकर्षमिदं नाटकम्। जर्मनमहाकविना गेटे इत्यमुना कालिदासविषये प्रोक्तं यत् ऐश्वर्यं यदि वाञ्छसि प्रियसखे शाकुन्तलं सेव्यताम्। सप्ताङ्केषु निबद्धेषु नाटकेऽस्मिन् हस्तिनापुरनरेशस्य, दुष्यन्तस्य, तापसकन्यायाः, शकुन्तलायाः च प्रणयकथा वर्णितास्ति। चतुर्थः अङ्कः नाटकेऽस्मिन् सर्वाधिकसुरम्यः अस्ति। विषयेऽस्मिन् कथनमिदमपि सुप्रसिद्धं यत् काव्येषु नाटकं रम्यं, तत्र रम्या शकुन्तला, तत्रापि च चतुर्थोऽङ्क, तत्र श्लोकचतुष्टयम्। अङ्कस्यास्य विष्कम्भके शून्यमनसा शकुन्तला अनभिज्ञावस्थायां दुर्वासा ऋषेः शापस्य भागी अभूत्, यत् दुष्यन्तः तां विस्मरिष्यति इति। नाटकस्य मध्ये नायकनायिकयोः वियोगः, अन्ते च तयोः संयोगः उपवर्णितः। कालिदासेन नाटकस्यारम्भे भौतिकाकर्षणयुतस्य प्रेम्णः निरूपणं कृतं, परं तयोः विरहद्वारा परम अन्ते तयोः तपःपूतस्य प्रेम्णः प्रकाशनमपि कृतम्। अनेन कालिदासप्रणीतानां कृतीनां माध्यमेन तस्य काव्यशास्त्रीयवैशिष्ट्यम् अवगम्यते। केवलं प्रशंसायै एव कालिदासः कविकुलगुरुः, कविताकामिनीविलासः, कनिष्ठिकाधिष्ठितश्च न कथ्यते, अपि तु स्वरचनाकौशलेन तेन न केवलं तत्कालीनसहृदयसामाजिकानां हृदये स्वस्थानं सुनिश्चितम्, अपि तु सम्प्रत्यपि वैश्विकपटले कालिदाससदृशः द्वितीयः रचनाकारः न दरीदृश्यते। अधुनैव भवद्भिः श्रुतं वार्ता। अस्य विषयः आसीत् कालिदासस्य साहित्यपरिचयः। वार्ताकर्त्री अस्ति डॉक्टर शिक्षा सेमवालः। अनेन सहैव कार्यक्रमोऽयं परिसमाप्यते। नमो नमः।